ओम त्रिजडं त्रिगुणाकारं त्रिनेत्रं च क्रियायुधं त्रिजन्मभावसंहारं एकबिल्वं शिवार्पणम् त्रिजातैर्यपत्रैश्च अचित्रैकोमलैश्वरै तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षेश स्पर्शनं पावनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् समग्रामेषु विश्वेषु तडागे वनगोपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या प्रदानेन एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रेश्च कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् गया प्रयागौ दुष्टा च एकबिल्वं शिवार्पणम् उमया सह देवेशं वाहनं नन्दिशङ्करम् उच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम् बिल्वाष्टकं विनं पुण्यं व्यापरेश्वसन्निधौ शिवलोकमास्मोति शिवेन समो हर नमः पार्वती